ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः मुगिलचल्ल वेणुगोपाल दत्तात्रेय नमः। ओम शामं जामं ओम ह्रां दौं त्रं गं ओम नमः शिवाय वेणुदत्तात्रेय नमः। ओम ऐं द्रौं ब्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ओम ह्रीं ह्रां ह्रीं ह्रां विष्णुशक्तये नमः। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। ओम रुद्रदेवतायै नमः। ओम रुद्रोपनिषत्। रुद्रोपनिषत्। विश्वमयो ब्राह्मणः शिवं व्रजति ब्राह्मण पंचाक्षरमनुभवति ब्राह्मण शिवपूजारतः शिवभक्ति विहीनश्चेत् स चण्डाल उपचण्डालः चतुर्वेदज्ञोऽपि शिवभक्त्यां भवति शिवभक्त्यान्तर्भवतीति स एव ब्राह्मणः अधमश्चाण्डलोऽपि शिवभक्तोऽपि ब्राह्मणाश्चेष्टतरः ब्राह्मणस्त्रिपुण्डधृतः अत एव ब्राह्मणः शिवभक्तेरेव ब्राह्मणः शिवलिङ्गार्चनयुतश्चाण्डलोऽपि स एव ब्राह्मणाधिकोऽवति अग्निहोत्रवसिताश्चिवभक्त चाण्डालव्यस्तविभूतिः शुद्धाः शुद्धा कपिशा वाक्श्वेतजापि धूम्रवर्णा वा विरक्तानां तपस्विनां शुद्धा गृहस्थानां निर्मलविभूतिः तपस्विभिः सर्वभस्मदार्यं यद्वा शिवभक्तिसम्पुष्टं सदापि तद्भसितं देवताधार्यम्। ॐ अग्निरिति भस्म वायुरिति भस्म स्थलमिति भस्म जलमिति भस्म यो वेति भस्म इत्याद्युपनिषत्कारणं तत्कार्यम् अन्यत्र विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्यां नमति संपतत्रयीद्व्यावापृथिवी जनयन् देव एकः तस्मात् प्राणलिङ्गी शिवः शिव एव प्राणलिङ्गी जटाभस्मदारोऽपि प्राणलिङ्गी हि श्रेष्ठः प्राणलिङ्गी शिवरूपः शिवरूपः प्राणलिङ्गी जङ्गमरूपः शिवः शिव एव जङ्गमरूपः प्राणलिङ्गिनां शुद्धसिद्धिर्न भवति प्राणलिङ्गिनां जङ्गमपूज्यानां पूज्यतपस्विनामधिकश्चण्डालोऽपि प्राणलिङ्गी तस्मात् प्राणलिङ्गी विशेष इत्याह य एवं वेद स शिवः शिव एव रुद्रः प्राणलिङ्गे नान्यो भवति। ॐ आत्मा परशिवद्वयो गुरुः शिवः गुरूणां सर्वविश्वमिदं विश्वमन्त्रेण धार्यं दैवादीनं जगदिदं तद्दैवं तन्मन्त्रात्तनुते तन्मे दैवं गुरुरिति गुरूणां सर्वज्ञानिनां गुरुणा दत्तमेतन्नेतदन्नं परब्रह्म ब्रह्मस्वानुभूतिः गुरुः शिवो देवः गुरुः शिव एव लिङ्गम् उभयोर्मिश्रप्रकाशत्वात् प्राणवत्वात् महेश्वरत्वाच्च शिवस्तथैव गुरुः यत्र गुरुस्तत्र शिवः शिवगुरुस्वरूपो महेश्वरः भ्रमरकीटकारे कार्येण दीक्षिताः शिवयोगिनः शिवपूजापथे गुरुपूजाविधौ च महेश्वरपूजनान्मुक्ताः लिङ्गाभिषेकं निर्माल्यं गुरोरभिषेकतीर्थं महेश्वरपादोदकं जन्ममालिन्यं
क्षालयन्ति तेषां प्रीतिः शिवप्रीतिः तेषां तृप्तिः शिवतृप्तिः तैश्च पावनो वासः तेषां निरसनं शिवनिरसनम् आनन्दपारायणः तस्मात् शिवं व्रजन्तु गुरुव्रजन्तु इत्येव पावनम् इति रुद्रोपनिषत् सम्पूर्णम्। अध ओम श्री पंचब्रह्म उपनिषत् प्रारंभः। ओम पंचब्रह्मोपनिषत्। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांतिः शांतिः शांतिः। अथ पैप्पलादो भगवान् भोगिमादौ किं जातमिति सद्यो जातमिति किं भगव इति त्याघोर इति किं भगव इति वामदेव इति किं वा पुनरिमे भगव इति तत्पुरुष इति किं वा पुनरिमे भगव इति सर्वेषां दिव्यानां प्रेरयिता ईशान इति ईशानो भूतभवस्य सर्वेषां देवयोनिनाम्। कतिवर्णाः कतिवेदाः कतिशक्तयः यत्सर्वं तद्गुह्यं तस्मै नमो महादेवाय महारुद्राय प्रोवाच तस्मै भगवान् महेशः गोप्याद्गोप्यतरं लोके यद्यस्ति शृणु सकल तद्यो जातं महीपूषा रमा ब्रह्मा त्रिवृत्स्वरः ऋग्वेदो गार्हपत्यं च मन्त्रा सप्तः सर्वस्वरास्वदास्तदा वन्नं प्रीपन्नं पीतं क्रियाशक्तिः सर्वाभीष्टफलप्रदम् अघोरं सलिलं चन्द्रं गौरीवेदद्वितीयकं नीरदाभं स्वरं सान्द्रं दक्षिणाग्निरुदाहृतं पञ्चाशद्वर्णसंयुक्तं स्थितिरिच्छाक्रियान्वितं व्यक्तिरक्षणसंयुक्तं सर्वाघौघविनाशनं सर्वदुष्टप्रशमनं सर्वैश्वर्यफलप्रदं वामदेवं महाबोधदायकं पावकात्मकं विद्यालोकसमायुक्तं भानुकोटिसमप्रभं प्रसन्नं सामवेदाख्यं गानाष्टकसमन्वितं धीरस्वरमधीनं चाहवनीयमनुत्तमं ज्ञानसंहारसंयुक्तं शक्तिद्वयसमन्वितं वर्णं शुक्लं तमोमिश्रं पूर्णबोधकरं स्वयं धामत्रयनियन्तारं धामत्रयसमन्वितं सर्वभवसौभाग्यदं नॄणां सर्वकर्मफलप्रदम् अष्टाक्षरसमायुक्तमष्टपत्रान्तरस्थितं यत्तत्पुरुषं प्रोक्तं वायुमण्डलसंवृतं पञ्चाग्निना समायुक्तं मन्त्रशक्तिनियामकं पञ्चाशत्स्वर वर्णाख्य अथर्ववेदस्वरूपकं कोटिकोटिगणाध्यक्षं ब्रह्माण्डाखण्डविग्रहं वर्णं रक्तं कामदं च स्वसर्वादिव्यादिभेषजं रोष्ठस्थितिलयादीनां कारणं सर्वशक्तिदृक् अवस्थात्रितयातीतं तुरीयं ब्रह्मसंज्ञितं ब्रह्मविष्णुवादिभिः सर्वेषां जनकं परम् ईशानं परमं विद्यात् प्रेरकं बुद्धिसाक्षिणम् आकाशात्मकमव्यक्त ओङ्कारस्वरभूषितं सर्वदेवमयं शान्तं शान्त्यतीतं स्वरात् बहिः अकारादिस्वराद्यक्षमाकाशमयविग्रहं पञ्चकृत्यनियन्तारं पञ्चब्रह्मात्मकं बृहत् पञ्चब्रह्मोपसंहारं कृत्वा स्वात्मनि संस्थितं त्वमाया वैभवान् सर्वान् संहृत्य स्वात्मनि स्थितः पञ्चब्रह्मात्मकातीतो भासते स्वस्वतेजसा
आधावन्ते च मध्ये च भासते नान्यहेतुना मायया मोहिता शम्भोर्महादेवं जगद्गुरुं न जानन्ति हि सुरा सर्वे सर्वकारणकारणं न सन्दृशे तिष्ठति रूपमस्य परात्परं पुरुषं विश्वधाम येन प्रकाशते विश्वं यत्रैव प्रविलीयते तद्ब्रह्म परमं शान्तं तद्ब्रह्मास्मि परं पदं पंचब्रह्मविदं विद्या सद्यो जातादिपूर्वकं दृश्यते श्रूयते यच्च पंचब्रह्मात्मकं स्वयं पंचधा वर्तमानं तं ब्रह्मकार्यमिति स्मृतं ब्रह्मकार्यमिति ज्ञात्वा ईशानं प्रतिपद्यते पंचब्रह्मात्मकं सर्वं स्वात्मनि प्रविलाप्य च सोऽहमस्मीति जानीयाद् विद्वान् ब्रह्मामृतो भवेत् इत्येतद्ब्रह्म जानीयाद्यः समुक्तो न संशयः पंचाक्षरमयं शम्भुं परब्रह्मस्वरूपिणं नकारादि यकारान्तं ज्ञात्वा पंचाक्षरं जपेत् सर्वं पंचात्मकं विद्यात् पंचब्रह्मात्मतत्त्वतः पंचब्रह्मात्मिकीं विद्यां योधीति भक्ति भावितः स पंचात्मकतामेत्य भासते पंचधा स्वयं एवमुक्त्वा महादेवो गालवस्य महात्मनः कृपां चकार तत्रैव स्वान्तधिमगमत् स्वयं यस्य श्रवणमात्रेण श्रुतमेव श्रुतं भवेत् अमतं च मतं ज्ञातमविज्ञातं च सकल एकेनैव तु पिण्डेन मृत्तिकायाश्च गौतम विज्ञातं मृडयं सर्वं मृदभिन्नं हि कार्यकम् एकेन लोहमणिना सर्वं लोहमयं यथा विज्ञातं स्यादधैकेन नखानां कृन्तनेन च सर्वं कार्ष्णाय संज्ञातं तदभिन्नं स्वभावतः कारणाभिन्नरूपेण कार्यं कारणमेव हि तद्रूपेण सदा सत्यं भेदेनोक्तिर्मृषा खलु तच्च कारणमेकं येन भिन्नं नो भयात्मकं वेद सर्वत्र मिथैव धर्मादेरनिरूपणात् अतश्च कारणं नित्यम् एकमेवाद्वयं खलु अत्र कारणमद्वैतं शुद्धचैतन्यमेव हि अस्मिन् ब्रह्मपुरे वेश्मादहरं यदिदं मुने पुण्डरीकं तु तन्मध्ये आकाशोदहरोऽसि तत् स शिवः सच्चिदानन्दः सोऽन्वेष्टव्यो मुमुक्षिभिः अयं हृदि स्थितः साक्षी सर्वेषामविशेषतः तेनायं हृदयं प्रोक्तः शिवः संसारमोचकः इत्युपनिषत् ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति पंचब्रह्मोपनिषत्सम्पूर्णम् लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।